त्वत्वा देहं तरं जन्म नैति मामेति सोऽर्जुन वीतराग भयक्रोध मन्मय मामुपाश्रितः भवज्ञानो तपसा पूतमद्भावमनसुति यद्यथा मां प्रपद्यन्ते तदेव भजाम्यहं माम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तरमपि मां विद्य कर्तरमव्ययम् तद्विद्धि प्रणिपातेन परिस्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः विद्या विनय संपन्ने ब्राह्मणे गावि हस्तिनि शुनिक्षैव स्वपाके च पंडितः समदर्शिनः यहि समसर्जन भोग दुःख योनय एव ते आद्यन्ते वन्द कौन्तेय न तेषु रमते बुद्धः भोक्तराम यज्ञतपसां सर्वलोकमहेश्वरं सुहृतां भूतानां ज्ञात्वा मां शान्तिमृच्छति युक्ताहार विहारस्य युक्तचेतस्य कर्मसु युक्तस्वप्नवबोधस्य योगो भवति दुःखः प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समः शुनिक्षणां धर्मतां गेहे योगो भ्रष्टोऽभिजायते योगिनामपि सर्वेषां मद्गतेरात्मनात्मना श्रद्धवान् न जायते।